श्रीगुरुभ्यो नमः। श्रीशंकराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्रश्रवणालसानां बोधाय कुरुवे कमपि प्रयत्नम्। अष्टमश्लोकस्य व्याख्याने पञ्चीकरणप्रक्रियापर्यन्तं ह्यः अस्माभिः पठितम्। पञ्चीकरणं निरूप्य श्रुतिबोधिते त्रिवृत्करणप्रकारे केषाञ्चन अभ्युपगमः दृश्यते इति दृष्टम्। कल्पतरुकाराणां श्लोकं दृष्ट्वा इदं वाचस्पतिमिश्रादिभिः अङ्गीकृतम् इति अवगन्तुं शक्नुमः। अतः तस्य मतस्य कः प्रकारः इति किञ्चित् अवलोक्य अग्रिमं विचारम् अनुवर्तयामः। पूर्वतनपङ्क्तिं पठित्वा अनुवर्तयामि। अत्र च त्रिवृतमेकैकां करवाणी इति श्रुतेः त्रिवृत्करुवत उपदेशादिति सूत्राच्च त्रयाणामेव मेलनप्रतीतेश्च त्रिवृत्करणमेव केचिन् मन्यन्ते इति यः प्रतिज्ञा काचित् कृता आसीत्। श्रुतिः छान्दोग्यश्रुतिः त्रिवृतमेकैकां करवाणी, अस्यां श्रुतौ तेजसः अपां पृथिव्याश्च त्रयाणामेव भूतानां मिश्रणं प्रतिपादितम्। अर्थात् तत्रापि तेजसः अपां पृथिव्याश्च आदौ द्विधा विभागः, अवशिष्टे अर्धभागे पुनः द्विधा विभागः। तं स्व द्वितीयार्धभागस्य अर्धं भागम् अन्यस्मिन् भूते निवेशनं कुर्मः चेत् सा त्रिवृत्करणप्रक्रिया भवति। तथा च त्रिवृत्करणम् अस्ति, त्रिवृत्करणमेव समीचीनम् इति प्रमाणीकर्तुं तस्मिन् पक्षे सूत्रस्यापि उल्लेखः क्रियते, त्रिवृत्कुर्वतः उपदेशात् इति। ब्रह्मसूत्रस्य एकं सूत्रमिदम्। एवमेव श्रुतादेव त्रयाणां भूतानां मिश्रीकरणस्य उपलब्धेः अनुभवप्रकारोऽपि दर्शितः। यदग्नेः रोहितं रूपं तत्तेजसः, यदग्नेः शुक्लं रूपं तदपा, यदग्नेः कृष्णं रूपं तत् पृथिव्याः इत्येवं जगति उपलभ्यमानेषु पदार्थेषु त्रयाणामेव भूतानाम् अंशस्य अनुभवः तत्र प्रदर्शितः। अतः मेलनप्रतीत्या श्रुत्या सूत्राच्च त्रिवृत्करणमेव उचितम् इति केचिन् मन्यन्ते। केचिदित्युक्तौ वाचस्पतिमिश्रः, कल्पतरोः काराः इत्यादयः विवक्षिताः सन्ति। परन्तु तदपेक्षयापि पञ्चीकरणप्रक्रिया एव उचिता इति अत्र आचार्याणाम् अभिप्रायः वर्तते। कुतः इति युक्त्या प्रतिपादनं कुर्वन्ति। पश्यन्तु, केचिदेवं मन्यन्ते ते वियदधिकरणन्यायेन एव निराकृताः भवन्ति। तत्र वियदधिकरणम् इत्यपि एकम् अधिकरणमस्ति। ब्रह्मसूत्रे इदमेकम् अधिकरणं। तत्र वियदादीनाम् उपसंहारः कर्तुं शक्यते इत्याशयः व्युत्पादितः दृश्यते। उपसंहारो नाम संग्रहः इत्यर्थः। सृष्टिप्रक्रिया उपनिषत्सु भिन्नायां शाखायां केनचित् विशिष्टेन प्रकारेण निरूप्यते। सर्वस्यामपि प्रक्रियायां समाना शैली भवति इति न दृष्टम्। कुत्रचित् आकाशादारभ्य सृष्टिप्रक्रिया अस्ति, कुत्रचित् तेजसः सकाशादारभ्य सृष्टिप्रक्रिया वर्तते। यथा इदानीं तैत्तरीयके तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः इति आकाशादारभ्य सृष्टिप्रक्रिया अस्ति। तत्तेजो सृजत इत्येवम् आरभ्य तेजसः एव आरम्भः इति छान्दोग्योपनिषदि दृश्यते। तर्हि आकाशस्य ग्रहणं करणीयं वा न वा इति जिज्ञासायाम् आकाशस्यापि संग्रहः कर्तव्यः, तस्य उल्लेखः आदावेव सम्पादनीयः इति समाधानं सम्पादितमस्ति। तदत्र क्रमेण निरूप्यते। तथा हि
तैत्तिरीय उपनिषदि ते शाखिनः एवं पठन्ति तस्माद्वा एतस्मादात्मनः आकाशः सम्भूतः आकाशाद् वायुः वायोरग्निः इत्येवं श्रुतिः वर्तते अनुवर्तते इत्यादिश्रुतेः छान्दोग्ये च त्रयाणां तेजोपन्नानां सृष्टिश्रवणेऽपि द्वयोः उपसंहारः यथा इदानीं मया उक्तम् उपसंहारो नाम संग्रहः इत्यर्थः अन्यत्र उपनिषदि श्रूयमाणयोः वियद्वायोः आकाशवायुवोः अन्यत्र छान्दोग्ये निरूप्यमाणे सृष्टिप्रकारे संग्रहः एव उपसंहारः इत्युच्यते तत् करणीयम् अत्र इदानीम् आकाशस्य वायोः स्वीकारं यदि कुर्मः तत्तेजो सृजत इत्यत्र प्रथमतया तेजः सृष्टं तेजसः सृष्टिः आदौ जाता इति यः निरूपणप्रकारः वर्तते तस्य विरोधो भवति खलु इति कदाचित् शङ्का स्यात् किमर्थं तेजसः प्राथम्यं छान्दोग्यश्रुतिः बोधयति आकाशः प्रथमः अथवा आकाशः उत्पद्यते इति आकाशरूपस्यापि भूतस्य निरूपणं तैत्तिरीयोपनिषत् करोति यदि अत्र आकाशस्य वायोश्च उभयोः भूतयोः उपसंहारं कुर्मः तर्हि तेजसः प्राथम्यम् इति धर्मस्य भङ्गः स्यात् खलु तद्विरोधः भवति इति कृत्वा एतेषाम् उपसंहारः मा भूत् इति प्रश्नः भवितुमर्हति इदं मनसि निधाय उत्तरमुच्यते तेजः प्राथम्यपदार्थधर्मापेक्षया आकाशवायुपदार्थयोः बलीयस्त्वात् अत्र कश्चन नियमः वर्तते धर्मधर्मिणोर्मध्ये धर्मिणः एव प्राबल्यम् इति पदार्थधर्मापेक्षया पदार्थस्य बलवत्वमस्ति तेजः धर्मी आकाशोऽपि धर्मी तेजसि प्राथम्यम् इति कश्चन धर्मः वर्तते आकाशस्य स्वीकारं कुर्मः चेत् केवलं तेजसि विद्यमानः प्राथम्यम् इति धर्मः केवलं भक्तो भवति नष्टो भवति तस्य निरूपणं कर्तुं न शक्यते परन्तु यदि आकाशस्य उपसंहारम् अकृत्वा तेजः एव प्रथमः तेजः एव प्रथमम् आकाशः आकाशरूपं भूतम् अत्र न स्वीक्रियते इति यदि वदामः आकाशस्य वायोः उभयोः अपि निरूपणं व्यर्थं तदप्रामाणिकमिति भवति अतः अत्र तेजःप्राथम्यस्वीकारे आकाशवायोः बाधः आकाशवायोः स्वीकारे तेजसि यः गुणः धर्मः वर्तते प्राथम्यमिति तस्य बाधः इति प्रसङ्गद्वयम् उभयोः प्रसङ्गयोः किमुचितम् इति चेत् धर्मापेक्षया धर्मी बलीयः इति कृत्वा पदार्थः भवति आकाशः वायुश्च पदार्थधर्मो भवति तेजसः प्राथम्यं तदपेक्षया आकाशादीनां प्राबल्यमिति कृत्वा तदेव स्वीकर्तुम् उचितम् इति युक्तिः तदर्थम् एषा पङ्क्तिः अस्ति तेजः प्राथम्यम् एव पदार्थधर्मः तदपेक्षया तेजः प्राथम्य पदार्थधर्मापेक्षया आकाशवायुपदार्थयोः आकाशः वायुश्च पदार्थौ तयोः बलीयस्त्वात् तयोः प्राबल्यमस्ति अतः छान्दोग्योपनिषदि सृष्टिप्रकारे आकाशवायोः उपसंहारः करणीयः स एव उचितः इत्याशयः अपि च युक्त्यन्तरं प्रदर्शयन्ति छान्दोग्ये च एकविज्ञानेन सर्वविज्ञानप्रतिज्ञानात् आकाशवायुवोः अचेतनयोः ब्रह्मकार्यत्वस्य अवश्यवाच्यत्वात् लोके आकाशः वायुः उभयोः प्रवेशः वर्तते अनुभवः वर्तते यदि ब्रह्मकार्यत्वेन ब्रह्म सृष्टौ आकाशस्य वायोश्च अन्तर्भावं न कुर्मः तर्हि ब्रह्मकार्य अतिरिक्तत्वम् आकाशस्य वायोश्च भवति तत्र च प्रतिज्ञा आदौ भवति यस्मिन् ज्ञाते सर्वमिदं ज्ञातं भवति इति तर्हि ब्रह्मणि ज्ञाते अन्यत् सर्वं ज्ञातं भवेद् नाम अन्यत् सर्वं ब्रह्मणः कार्यम् इति वक्तव्यम् आकाशः वायुः इति जडौ द्वौ पदार्थौ
ब्रह्मसृष्टौ यदि न अन्तः योज्येते तर्हि ब्रह्मकार्य अतिरिक्ते ते द्वे अथवा तौ द्वौ पदार्थौ ब्रह्मकार्यापेक्षया अतिरिक्तौ इति भवतः। तदानीं ब्रह्मणः ज्ञानात् तयोः अधिगमः न भवति इति प्रतिज्ञाहानिः इति दोषः भवितुमर्हति। अतः तयोः अपि ब्रह्मसृष्टौ एव ब्रह्मकार्यप्रपञ्चे एव अन्तर्भावः करणीयः इति मत्वा एकविज्ञानेन सर्वविज्ञानप्रतिज्ञानात् आकाशवायुवोः अचेतनयोः इदं विशेषणं भवति। तयोः ब्रह्मकार्यत्वम् अवश्यं वक्तव्यम्। ब्रह्मकार्यत्वस्य अवश्यवाच्यत्वात् तयोः उपसंहारः कर्तव्यः इति वाक्ययोजना करणीया। तत्र पञ्चानामेव मेलनेपि अवयव्यादि अनुवादेन त्रिवृत्करण उपपत्तिः। पश्यन्तु, अत्र पञ्चानामपि मिश्रणं क्रियते इति निरूपणं क्रियते चेदपि तत्र निरूपितस्य क्रमस्य कोऽपि विरोधः न भवति। तदेव अग्रे वर्ण्यते। त्रिवृतमेव इति मतकल्पनायां वाक्यभेदप्रसङ्गः स्यात्। इदानीं सर्वेषामपि ब्रह्मकार्यत्वेन अङ्गीकारः कर्तव्यः। आकाशस्य वायोश्च तदन्तर्भावः करणीयः। एवं कृत्वा पञ्चीकरणं न अङ्गीक्रियते तर्हि त्रिवृत्करणं वदामि, पञ्चीकरणं च न वदामि इति वाक्यभेदप्रसङ्गः स्यात्। अतः वाक्यभेदः मा भूतिति कृत्वा त्रिवृतमेव इति एवकारेण अवच्छेदः यदि क्रियते, पञ्चीकरणं न कथयामि इत्यर्थः लभ्यते एवकारेण, तदानीं त्रिवृतं करवाणि पञ्चीकृतं न करवाणि इति वाक्यद्वयम् एकस्मादेव वाक्यात् विधीयते इति श्रुत्वा वाक्यभेदः इति दोषः स्यात्। अतः इदं मा भूतिति कृत्वा अत्र मेलनप्रतीतिः दर्शनीया भवति। मेलनप्रतीतिः नाम एकत्र सर्वेषामपि भूतानाम् अनुभवः प्रदर्शनीयः इत्याशयः। तदत्र क्रियते। त्रिवृत्कुर्वतः उपदेशादिति सूत्रं तु अनुवादकत्वात् न पञ्चीकरणं न्यायसिद्धं बाधितुमुत्सहते। श्रुतिः तु अत्र बाधं न जनयति। मेलनप्रतीतिश्च पश्चात् प्रदर्श्यते। सूत्रं प्रमाणं तदत्र पञ्चीकरणं बाधते वा इति चेत् न। अत्र सूत्रं तु उपनिषदंशस्य अनुवादकमेव। उपनिषदतिरिक्तं किञ्चित् अज्ञातम् अंशं न बोधयति। सूत्राणाम् इदमेव कार्यम् उपनिषदां तात्पर्यनिर्णयः इति। अतः उपनिषद् अनुवादकत्वमत्र वर्तते इति कृत्वा सूत्रात् उपनिषत्सिद्धस्य न्यायसिद्धं नाम युक्तिभिः साधितस्य पञ्चीकरणसिद्धान्तस्य बाधः सूत्रात् न भवति इति आशयः। नकारः तत्र योजनीयः। त्रिवृत्कुर्वतः उपदेशात् इति सूत्रम् अनुवादकम् इति कृत्वा पञ्चीकरणं यत् न्यायसिद्धं वर्तते तत् बाधितुं न उत्सहते, बाधनं कर्तुं न शक्नोति इत्याशयः। एकं क्षणम्। अनुवर्तयामः। मेलनप्रतीतिश्च शरीरादौ पञ्चानाम् अविशिष्टा एव। पश्यन्तु, यथा एकत्रैव त्रयाणां भूतानाम् उपलब्धिर्भवतीति तथा पञ्चानामपि भूतानाम् एकस्मिन्नेव शरीरे अस्माकम् अनुभवः वर्तते। शरीरस्य अवकाशप्रदातृत्वात् आकाशः शरीराधारः भवति। वायोश्च
स्पर्शः देहेन अनुभूयते। तेजादीनां तु अनुभवः श्रुतावपि प्रदर्शितः लोकेपि अस्ति। अतः पञ्चानामपि भूतानाम् अत्र अनुभवः भवति इति कृत्वा मेलनप्रतीतिः अपि वर्तते। इदम् अविशिष्टं नाम समानम् इत्याशयः। समानं कुत्र इति चेत् पञ्चसु अपि भूतेषु मेलनप्रतीतिः समाना भवति। अतः श्रुत्या सूत्रेण प्रतीत्या च युक्तिसिद्धस्य पञ्चीकरणप्रकारस्य बाधः कर्तुं न शक्यते इत्याशयः। अपि च पञ्चीकरणे भाष्यकाराणां सम्मतिरेव वर्तते इति वक्तुम् अग्रिमा पङ्क्तिः वर्तते। पञ्चीकृतपञ्चभूतानि इति च भाष्यवचनं। भाष्यकाराणां वचनम् एवं वर्तते भाष्ये, पञ्चीकृतपञ्चमहाभूतानि इति। अतः पञ्चीकरणं भाष्यकारैः इष्टमेव वर्तते इत्यतः अत्र प्रामाण्यमस्ति इति आशयः। तस्मात् अलम् अनेन अनात्मचिन्तनेन इति दिक्। एतावत्पर्यन्तम् आत्मा दृक्पदार्थः, तस्य विचारः पूर्वतया निरूपितः। ततः पश्चात् दृश्यप्रपञ्चस्य विचारः क्रमेण निरूपितः। दृश्यप्रपञ्चश्च आत्मनः सकाशादन्यः। सः विचारः एतावत्पर्यन्तं यः प्रतिपादितः सः पर्याप्तः इति उक्त्वा अग्रे अनुवर्तनं क्रियते। तानि च पञ्चीकृतानि पञ्चमहाभूतानि मूर्ताख्यानि मिलित्वा एकं कार्यम् इन्द्रियाणाम् अधिष्ठानं भोगायतनम् उत्पादयन्ति। प्रश्नः कश्चन। तत्र छान्दोग्यभाष्ये त्रिवत्करणनिरूपणावसरे पञ्चीकरणस्य उपलक्षणमिति भाष्यकारेणैव उक्तं वर्तते। तर्हि किमर्थमयं विचारः? समीचीनम्। अयं विचारः तत्र भाष्यकारेण कृतः वर्तते। यः भाष्यं न पठितवान्, एदं भाष्यभागं न दृष्टवान्, तस्य अयं प्रश्नः। तस्य प्रश्नस्य उल्लेखं कृत्वा सः प्रश्नः कथं निराकर्तव्यः इति विचारः अत्र निरूपितः। सः विचारः ज्ञायते चेत् अवश्यम् अयं प्रश्नो न भवति। तदज्ञात्वा एव अयं प्रश्नः उत्तिष्ठते। पूर्वपक्षं श्रुत्वा सिद्धान्तत्वेन अत्र निरूपणं कृतम्। अग्रे एतावता आरम्भे दृश्यप्रपञ्चस्य विभागः यः प्रदर्शितः आसीत्, अव्याकृतं मूर्तम् अमूर्तमिति। तत्र अव्याकृतस्य निरूपणं जातम्, अमूर्तस्य निरूपणं जातम्, इदानीं मूर्तं निरूपितम्। इदम् अथवा एतानि पञ्चीकृतानि पञ्चमहाभूतानि मिलित्वा एकं कार्यमुत्पादयन्ति। कार्यं नाम अत्र प्रकृते शरीरम् इत्याशयः। इदं शरीरं कीदृशम् इति चेत् इदं भोगायतनं। भोगः नाम सुखदुःख अन्यतर अनुभवः। अस्माकं कर्मणां फलं भवति, पुण्यस्य सुखं फलं, पापस्य दुःखं फलम् इति फलं द्विविधम्। अनयोः अनुभवः कर्तव्यश्चेत् अधिष्ठानं किमपि अपेक्षितं। तदाधारार्थम् एकं कार्यमुत्पादयति, तदेव इदं भोगायतनं शरीरम्। इदं च इन्द्रियाणां सर्वेषाम् अधिष्ठानभूतम्। इदं शरीरं पञ्चीकृतैः भूतैः उत्पद्यते इति उक्तम्। तदेव शरीरम् इत्युच्यते। अत्र शरीरेपि अन्ये अन्ये प्रकाराः सन्ति। शरीरभेदः कथं निर्वाह्यः नाम गुणभेदेन निर्वाह्यः। शरीरे यद्गुणप्राधान्यं भवति तद्गुणानुरोधेन तत् कस्य शरीरम् इति वक्तुं शक्यते। सः विचारः पश्चादस्ति। तत्र सत्त्वप्रधानं देवशरीरं, रजःप्रधानं मनुष्यशरीरं, तमःप्रधानं तिर्यगादिस्थावरान्तं शरीरम्। देवाः नाम अग्निः, इन्द्रः, वरुणः इत्यादयः। मनुष्याः इति वयमेव। तमःप्रधानं भवति तिर्यगादिस्थावरान्तं। तिर्यक्शरीरं नाम कीटादिकं, पशुः, पक्षिः इत्यादिकं विवक्षितं। स्थावरं नाम वृक्षः, सस्यम् इत्यादिकं विवक्षितम्। एवं शरीरेपि गुणभेदेन भेदः कर्तव्यः। तस्य च शरीरस्य पाञ्चभौतिकस्यापि चित्ररूपस्य इव क्वचित् न्यूनाधिकभावः भूतानां न विरुध्यते। अत्र
शरीराणि पञ्चभिः भूतैः निर्मितानि चेदपि यथा चित्ररूपं बहुभिः रूपैः मिलित्वा जायते तत्र बहूनां रूपाणां स्वीकारकाले किञ्चित् रूपं न्यूनं भवति किञ्चित् अधिकं भवति तद्वदत्रापि शरीरेषु निर्मातव्येषु सत्सु तत्र स्वीकर्तव्यानां भूतानां न्यूनाधिकभावः वक्तव्यः भवति यतः कानिचन शरीराणि पार्थिवानि भवन्ति पार्थिवानि इति कृत्वा केवलं पृथिवी एव तत्र उपादानं वा इति चेत् न सर्वाण्यपि भूतानि तत्र उपादानत्वेन तिष्ठन्ति परन्तु पार्थिवत्वम् अधिकं भवति पृथिवी अधिकरूपेण तत्र उपादानीभूता भवति अन्येषां न्यूनत्वं भवति एवं जलीयं शरीरं स्वीकुर्मः चेत् तत्र जलम् अधिकरूपेण उपादानत्वेन तिष्ठति एवं वायवीयं शरीरं तैजसं शरीरम् इत्यादिकं विभागः कर्तव्यः अतः एषा पङ्क्तिः लिखिता यथा चित्ररूपस्य निरूपणकाले रूपाणाम् उपादानभूतानां न्यूनाधिकभावः वक्तुं शक्यते तथा अत्रापि पाञ्चभौतिकं चेदपि शरीरं तत्र भूतानाम् उपादानकाले न्यून अधिकभावः वक्तव्यः एवं विषयाः अपि पञ्चीकृत एकभूतजन्याः चतुर्दश भुवनाख्याः ऊर्ध्वम् अध्यधो भावेन सत्तरजस्तमोंश प्रधानाः भवन्ति पश्यन्तु अत्र विषयाः इत्यनेन चतुर्दश भुवनानाम् उल्लेखः कृतः वर्तते चतुर्दश भुवनानि च एवं प्रसिद्धानि सन्ति क्रमेण सप्त ऊर्ध्वलोकाः सप्त अधोलोकाः भूः इति मध्ये स्वीकृत्य भूर्लोकः भुवर्लोकः महर्लोकः भूः भुवः सुवः महः जनः तपः सत्यम् इति सप्तलोकाः ऊर्ध्वलोकाः अधोलोकाः अपि सप्त सन्ति भूलोकादधः अतल वितल सुतल तलातल रसातल महातल पातालाः इति सप्त अधोलोकाः क्रमेण वर्तन्ते ते एव अत्र शरीरस्य भोग्यस्य च विषयस्य आधारभूताः तेऽपि विषयाः इति शब्देन व्याख्यातव्याः इति उक्तम् एवं विषयाः अपि पञ्चीकृत एकैकभूतजन्याः चतुर्दश भुवनाख्याः ऊर्ध्वम् अध्याधो भावेन सत्वरजस्तमोंश प्रधानाः एकैकस्मिन्नपि लोके एकैकः गुणः अधिकः अन्यौ द्वौ गुणौ न्यूनौ इति विभागेन लोकानामपि उत्पत्तिर्भवति इति अस्ति अयं कथं प्रकारः भवति इति अस्माभिः पुराणेषु एव द्रष्टव्यं भवति पुराणेषु कस्मात् गुणात् कथं कस्य कस्य लोकस्य उत्पत्तिर्भवति इति विस्तरेण निरूपणं दृश्यते इति चतुर्दश भुवनानाम् उत्पत्तिर्भवति इदं सर्वं मिलित्वा एतावत्पर्यन्तं यद्यदपि उक्तं स्थूलं भुवनानि च अन्तर्भाव्य सर्वमिदं ब्रह्माण्डः इत्युच्यते एतत् सर्वं ब्रह्माण्डाख्यं विराडिति मूर्तमिति च उच्यते सूक्ष्मभूतानि विहाय तैः उत्पन्नं सर्वमपि स्थूलभूतं वस्तु वर्तते तत् समग्रमपि ब्रह्माण्डशब्देन विवक्षितमस्ति तदेव विराट् इत्यपि उच्यते पूर्वं यत्कथितं दृश्यः त्रिविधः इति अव्याकृतं मूर्तम् अमूर्तमिति तत्र मूर्तशब्देन अयमेव स्थूलप्रपञ्चः विवक्षितः अयम् औपनिषदः सृष्टिक्रमः इत्थमस्माभिः एतावत्पर्यन्तं सृष्टिविचारः दृष्टः अयमेव अध्यारोपः इत्युच्यते वेदान्तसिद्धान्ते शुद्धे ब्रह्मणि अविद्यां निमित्तीकृत्य अत्र आरोपः कृतः इतः परम् अपवादः निरूपणीयः अपवादो नाम नेति नेति इत्यादि प्रकारेण कल्पितस्य पदार्थस्य नाशः प्रदर्शनीयः सः इतः परं क्रियते लयक्रमः पश्यन्तु तद्विपरीतः लयक्रमः तद्विपरीतः नाम सृष्टिक्रमविपरीतः लयक्रमः आकाशाद् वायुः वायोरग्निः अग्नेरापः इति एवं क्रमः सृष्टौ अस्ति चेत् पृथिव्याः जले लयः जलस्य अग्नो लयः इति विपरीतक्रमेण विलोमक्रमेण लयः सम्भवति तदेव अत्र उक्तं तद्विपरीतः लयक्रमः कथम् इति निरूप्यते
पंचीकृत पंचमहाभूत तत्कार्यात्मकं विराडाख्यं पृथिव्यादि एकैकभूतलयेन अमूर्ते अपंचीकृत पंचमहाभूतात्मके हिरण्यगर्भाख्ये स्वकरणे लीयते। पंचमहाभूतानि सूक्ष्मभूतानि महाभूता स्थूलभूतानां करणरूपाणि। तैः सूक्ष्मैः भूतैः स्थूलम् इदं भूतम् अथवा स्थूलः अयं प्रपञ्चः उत्पादितः। अस्य सर्वस्यापि कार्यक्रमेण तत् स्वकारणे इति लीनं भवति। यथा इदानीम् उक्तवान् पृथिव्यादिकं स्वस्वकारणक्रमेण लीनं भवति। अन्तिमा सृष्टिः अथवा अन्तिमस्थाने उत्पन्ना नाम पृथिवी एव। अतः पृथिव्याः लयः भवति जले। जलम् अग्नेः सकाशात् उत्पन्नम्, अतः जलस्य अग्नौ लयः। अग्निश्च वायौ लीयते, वायुश्च आकाशे लीयते इति पंचीकृतभूतेषु आदौ लयक्रमः। पंचीकृत पंचमहाभूत तत्कार्यात्मकं विराडाख्यम् इदं पूर्वतनं यदुक्तं तस्य संग्राहकं वाक्यमस्ति। पंचमहाभूतानि तत्कार्याणि च पंचीकृतरूपाणि, तेषां मेलनं पंचीकृत पंचमहाभूत तत्कार्यात्मकं विराडाख्यं ब्रह्माण्डम् इत्युक्तम्। तत् पृथिव्यादि एकैकभूतलयेन, आदौ पृथिवीलयः, जललयः, अग्नेः लयः इति क्रमेण अमूर्ते, अमूर्तप्रपञ्चो नाम सूक्ष्मप्रपञ्चः, अमूर्तपदार्थो नाम सूक्ष्मः पदार्थः इत्युक्तौ सूक्ष्मभूतानि तत्र विवक्षितानि सन्ति। तस्मिन् अमूर्ते कुत्र अपञ्चीकृत पंचमहाभूतात्मके, तस्य संज्ञा पूर्वमुक्ता हिरण्यगर्भः इति संज्ञा। तस्मिन् स्वकरणे, अत्र स्वम् इत्यनेन स्थूलप्रपञ्चः मूर्तप्रपञ्चः विवक्षितः। तस्य स्वकरणे, स्थूलकरणं किं सूक्ष्मं, तस्मिन् लीयते स्थूलम् इति आशयः। सः एव दैनन्दिनः प्रलयः। पृथिव्यादीनां समग्रब्रह्माण्डस्य च अपञ्चीकृते महाभूतादौ हिरण्यगर्भाख्ये यः लयः उच्यते, अयं लयः दैनन्दिनः प्रलयः इति। इदं श्रुत्वा कदाचित् भ्रमः स्यात्। दिनम् अस्माकं यदस्ति प्रतिदिनम् अयं लयः भवति वा इति। इदम् अस्माकं दिनम् उपलक्ष्य न उक्तं वर्तते। हिरण्यगर्भस्य यद्दिनम् इति भाति, रात्रौ तस्य या रात्रिः भवति तदानीम् अस्य सर्वस्यापि प्रलयः भवति इति पुराणस्य निरूपणं वयं द्रष्टुं शक्नुमः। तत्र संकर्षणमुख अनलात्, संकर्षणमुखस्य मुखात् यद् अग्निः उत्पद्यते तेन सर्वस्यापि नाशो भवति। तस्य सर्वस्यापि लयानन्तरं ब्रह्मलोके सर्वेषां अवस्थानं संभवति। तच्च रात्रौ भवति इति कृत्वा दिनस्य अवसानं तदानीं भवति। तस्य दिनस्य नाशकाले, समाप्तिकाले अयं लयः भवति इति कृत्वा दैनन्दिनः अयं प्रलयः इति विवेकः, न तु अस्माकं दिनं दृष्ट्वा। अनन्तरं वर्तते अमूर्तञ्च अव्याकृते परमेश्वर उपाधौ। मूर्तस्य लयः अमूर्ते पदार्थे, अमूर्तस्यापि प्रलयः भवति अव्याकृते। अव्याकृतञ्च सा भासा अविद्या या परमेश्वरस्य उपाधिभूता। तस्यां मूर्तसहित अमूर्तस्य पदार्थस्य प्रलयः भवति। तर्हि अव्याकृतस्य कुत्र लयः इति प्रश्ने सति अव्याकृतस्य तु प्रलयः नास्ति। प्रलयः नास्ति नाम आत्यन्तिकः प्रलयः न विवक्षितः। दैनन्दिनः रूपः अयं प्रलयः नास्ति, तस्य नाशः नास्ति इति अपेक्षे एव उच्यते, न तु अत्यन्तरूपेण। अव्याकृतस्य तु अनादित्वेन कारण अभावात् न लयः। मूर्तस्यापि कारणमस्ति, अमूर्तस्यापि कारणमस्ति, परन्तु अव्याकृतस्य जनकं किञ्चित् कारणं नास्ति इति कृत्वा तस्य दैनन्दिनः प्रलयः न उच्यते। किमर्थं दैनन्दिनः अयं लयः इत्यस्य व्याख्यानमेव कथं क्रियते? स्वकारणे सूक्ष्मरूपेण अवस्थानम्, अयमेव लयः इत्युच्यते। इदानीं स्वस्य कारणम् एव नास्ति चेत् अव्याकृतं कस्मिन् लीनं स्यात्?
अतः अव्याकृतस्य कारणाभावात् अयं लयः तस्य न उच्यते। अयमेव प्राकृतः प्रलयः। अमूर्तस्य पदार्थस्य अव्याकृते, अव्याकृतञ्च अविद्या साभासा विद्या, तस्याः एव अन्यद् नाम भवति प्रकृतिः इति। अतः प्रकृतौ साभासा विद्यायाम् अमूर्तस्य प्रपञ्चस्य यः लयः सः प्राकृतः प्रलयः इत्युच्यते। ब्रह्मज्ञानात् आत्यन्तिकः उच्छेदस्तु आत्यन्तिकः प्रलयः। यदा तु ब्रह्मज्ञानं जायते एतावता प्रलयौ द्वौ निरूपितौ, एकः दैनन्दिनः प्रलयः, द्वितीयः प्राकृतः प्रलयः। कदाचित् अन्येषु ग्रन्थेषु परिभाषादिषु अस्मिन् क्रमे वैपरीत्यं द्रष्टुं शक्नुमः। तत्र नित्यः, नैमित्तिकः, प्राकृतः, आत्यन्तिकः इति तं क्रमं पश्चात् विभज्य पश्यामः। अत्र अयं यः क्रमः अस्ति इदं मनसि कृत्वा अत्र पङ्क्तिः योजनीया अस्ति। तृतीयः प्रलयः उच्यते आत्यन्तिकः प्रलयः। अयं कीदृशः? यदा ब्रह्मसाक्षात्कारो भवति, अहं ब्रह्मास्मि इत्यनुभवात्मकः, तदानीं सर्वस्यापि जगतः नाशो भवति, सः एव आत्यन्तिकः प्रलयः इत्युच्यते। स च कारणक्रमेणैव। पश्यन्तु, दैनन्दिकप्रलये प्राकृतप्रलये च आदौ कार्यस्य नाशो भवति स्म, तदनन्तरं कारणस्य। परन्तु अस्य तु क्रमे आत्यन्तिके प्रलये तु आदौ कारणस्य लयः, तदनन्तरमेव कार्यस्य लयः। किमर्थम् इति चेत् ब्रह्मज्ञानेन अज्ञानस्य नाशो भवति, अज्ञानञ्च समग्रप्रपञ्चस्य कारणीभूतं। कारणं यदि नश्यति कार्यस्य स्वयमेव उच्छेदो भवति। अतः आत्यन्तिकप्रलये तु लयक्रमः कारणक्रमेणैव भवेत् इति योजना। तद्वदन्ति स च नाम आत्यन्तिकः प्रलयस्तु कारणक्रमेणैव। कारणोच्छेदादेव कार्य उच्छेदात्। उच्छेदशब्दस्य नाशः इत्यर्थः। कारणनाशादेव कार्यस्य नाशः अस्ति इति अस्य आशयः। सर्वञ्च सृष्टिप्रलयादिकं स्वप्नसृष्टिप्रलयवत् अपारमार्थिकमपि वासनादार्ढ्यात् व्यवहारक्षमम् इति न मायिकत्वेपि तुच्छत्वप्रसङ्गः। अत्र व्यावहारिकस्य पदार्थस्यापि पारमार्थिकं सत्त्वं नास्ति इति कृत्वा, यथा वन्ध्यापुत्रः, अनन्तरं शशशृङ्गः इत्यादयः असत्पदार्थाः सन्ति, तद्वत् समग्रस्यापि प्रपञ्चस्य असत्त्वं स्यात्, असत्पदार्थतुल्यत्वं स्यात् इति कश्चन आक्षेपः भवितुमर्हति। सः आक्षेपः मास्तु इति कृत्वा एवं पङ्क्तिः अत्र आचार्येण लिखिता अस्ति। सत्यम्, अस्य प्रपञ्चस्य अव्याकृतमूर्त अमूर्ताख्यस्य पारमार्थिकं सत्त्वं नास्ति। तथापि अस्य निरूपणं स्वाप्नप्रपञ्चनिरूपणापेक्षया विशिष्टं वर्तते। किमर्थम् उपनिषदि अयं क्रमः निरूपितः इति चेत् अस्य मायिकत्वमस्ति, तथापि व्यावहारिकं सत्त्वमपि वर्तते इति कृत्वा स्वप्नपदार्थापेक्षयापि कश्चन व्यत्यासः, तदपेक्षया किञ्चित् अधिकं सत्त्वम् अस्य वर्तते इति निरूपयितुम्, अथवा तस्य निरूपणात् अस्य व्यावहारिकत्वं युज्यते। जीवस्य साधकस्य उपासनादौ उपकारोऽपि भवति इति मनसि निधाय जागृत्प्रपञ्चस्य सृष्टिप्रलययोः निरूपणे किं वैयर्थ्यं नास्ति, सार्थक्यमेव अस्ति इति भावः। इदञ्च सर्वं सृष्टिप्रलयादिकं नाम एतावता निरूपितस्य प्रपञ्चस्य सृष्टिक्रमः लयक्रमश्च, एतद्द्वयमपि स्वप्नसृष्टिप्रलयवत् अपारमार्थिकम् इति सत्यं। यथा स्वप्नसृष्टिः स्वप्नप्रलयः पारमार्थिकः न, तद्वत् जागृत्सृष्टिः जागृत्प्रलयोऽपि पारमार्थिकः न। तथापि वासनादार्ढ्यात् स्वप्नपदार्थानां वासनाः न भवन्ति, परन्तु जागृत्पदार्थानां तु वासनाः अनुवर्तन्ते इति कृत्वा इदं व्यवहारक्षमं, लौकिकं व्यावहारिकं व्यवहारं सम्पादयितुम् इदं युक्तम् इति कृत्वा मायिकत्वमस्ति चेदपि मायायुक्तत्वम् अपि तुच्छत्वम् अस्य न भवति। तुच्छत्वं नाम असत्पदार्थत्वम् इत्याशयः। यथा च एतत् तथा व्यक्तम् आकरे। आकरः नाम ब्रह्मसूत्रादिकं प्रस्थानत्रयं विवक्षितं वर्तते। तत्र
स्वयं भाष्यकारैः अयं विचारः स्पष्टीकृतः दृश्यते। तत्र भाष्ये एवं पंक्तिं द्रष्टुं शक्नुमः। ननु भवन्मते जगतः असत्त्वेन तुच्छत्वम् इति चेत् इति पूर्वपक्षपङ्क्तिः। इदं श्रुत्वा आचार्यैः सिद्धान्तः प्रतिपाद्यते। क एवमाह जगत्तुच्छमिति। जगत्तुच्छमिति कः आह? वयं तु न ब्रूमः। आविद्यकत्वात् सदसद्विलक्षणम् इति अस्मद्दर्शनं। वेदान्तिनां तु अस्य असत्त्वं न अङ्गीक्रियते वेदान्तिभिः, परन्तु अस्माभिः इदं जगत् सदसद्विलक्षणं मिथ्यारूपं, सत्त्वमपि नास्ति पारमार्थिकम्, असत्त्वमपि नास्ति। अतः असत्त्वापत्तिः तु न भवति इति आकरे इदं द्रष्टुं शक्नुमः। आकरात् अस्य प्रामाण्यं रक्षितं भवति इति कृत्वा इदं वाक्यमत्र उक्तम्। एवञ्च एतावत्पर्यन्तं सृष्टिक्रमः निरूपितः, लयक्रमश्च निरूपितः। इदानीं श्लोकस्य प्रारम्भावसरे प्रसङ्गकाले तेन यः प्रश्नः पृष्टः आसीत्, जागृत्स्वप्नसुषुप्त्योः कथं व्यवस्था करणीया, असाङ्कर्येण कथं योजनं करणीयम् इति पृष्टमासीत्। तस्य उत्तरम् इदानीं सङ्गत्या निरूप्यते। एवं स्थिते जागरणादिव्यवस्था उच्यते। जागरणं नाम जाग्रदवस्था, स्वप्नः, सुषुप्तिः इति तिस्रः अवस्थाः। प्रत्येकम् अवस्थायाः स्वरूपं किं भवितुमर्हति इति निर्वचनम् इदानीं क्रियते। प्रथमा अवस्था वर्तते जाग्रदवस्था। इन्द्रियवृत्तिकालीन अर्थोपलम्भः जागरणम्। अर्थः पदार्थः वस्तु, तदुपलम्भः नाम ज्ञानं, तस्य प्राप्तिः, तदनुभवः। अयम् अनुभवः स्वप्नकालेपि अस्ति। स्वप्नकालेपि अस्माभिः पदार्थाः अनुभूयन्ते, परन्तु अयम् अर्थोपलम्भः इन्द्रियवृत्तिकालीनो वा इति अपेक्षितम्। इन्द्रियजन्यज्ञानावस्था जागृदवस्था इत्यपि अस्माभिः अन्यत्र लक्षणं श्रुतं स्यात्। सः एव अभिप्रायः अत्र विवक्षितः वर्तते। अर्थोपलम्भः अर्थज्ञानं किं कालीनकम् इति चेत् इन्द्रियाणि, इन्द्रियवृत्तिः यस्मिन् काले उत्पद्यते तस्मिन्नेव काले यदि अर्थोपलम्भः भवति सा अवस्था जागृदवस्था इत्युच्यते। स्वप्नकाले तु इन्द्रियाणाम् उपरमणं भवति, अतः तत्र अर्थोपलम्भः अस्ति चेदपि इन्द्रियवृत्तिकालीन अर्थोपलम्भत्वं नास्ति। अतः सुषुप्तौ तु अर्थोपलम्भः नास्त्येव। अतः इन्द्रियवृत्तिकालीन अर्थोपलम्भः जागरणम्। इन्द्रियवृत्तयः यस्मिन् काले जायन्ते तत्कालीनः अर्थोपलम्भः यत्र भवति सा अवस्था जागृदवस्था, तदेव जागरणम् इति अस्याः पङ्क्तेः अर्थः। इन्द्रियवृत्तिकालीन अर्थोपलम्भो जागरणम् इति सिद्धम्। अग्रिमं तत्र च मूर्तं विराडाख्यं भोग्यं प्रत्यक्षादिप्रमाण षट्केन व्यवह्रियमाणत्वात् व्यावहारिकं विश्वाख्येन जीवेन उपभुज्यते। इदं पूर्वं यद्यपि उक्तम्, अत्र पुनः निरूपणमेव क्रियते, उपसंहारः क्रियते। मूर्तः प्रपञ्चः विराडाख्यः, तदत्र भोग्यः। भोग्यः नाम भोगविषयः, सुखदुःख अनुभवार्थं विषयीभूतः इत्यर्थः। अयं च प्रपञ्चः कथं ज्ञायते? प्रत्यक्षादिषट्प्रमाणेन, प्रमाणषट्केन। प्रत्यक्षम्, अनुमानम्, आगमः, अर्थापत्तिः, अनुपलब्धिः, उपमानम् इति षट् प्रमाणानि सन्ति। एतेषां समूहः प्रमाणषट्कम्। अनेन अयं प्रपञ्चः व्यवह्रियते, अतः इदं व्यावहारिकं जगदित्युच्यते। अस्य उपभोगः केन क्रियते? विश्वरूपेण। जीवे त्रयः भेदाः प्रदर्शिताः, विश्वः, तैजसः, प्राज्ञः इति। तत्र विश्वरूपेण जीवेन अयं प्रपञ्चः भुज्यते, अनुभूयते इत्यर्थः। स च विश्वः, विश्वशब्दं किमर्थं प्राप्नोति, विश्वः इति शब्देन किमर्थं व्यवह्रियते इत्युच्यते। स च देहेन्द्रियादिषु प्रवेशात् व्यापनाद्वा विश्वः इत्युच्यते। अत्र धात्वर्थः निरूपितः। प्रथमः धातुः अस्ति विश् प्रवेशने इति, तर्हि प्रवेशः कुत्रचित् निरूपणीयः। द्वितीयः धातुः अस्ति विशल्र्व्याप्तने इति, विशल्र्व्याप्तौ इति।
तर्हि व्याप्तिः कुत्रचित् निरूपणीया। अयं विश्वः देहेन्द्रियादिषु प्रविशति इत्यर्थयोगेन विश्वः इति वक्तुं शक्यते, अथवा देहेन्द्रियादीन् व्याप्य तिष्ठति इति रूपा विश्वः इति वक्तुं शक्यते। इति धात्वर्थयोगात् अस्य विश्वत्वं कथम् इति निरूपितम्। अत्र यद्यपि विश्वेन अमूर्तम् अव्याकृतं च अनुमानादिना अनुभूयते, तथापि व्यावहारिकं सर्वं विश्वेनैव ज्ञायते इति नियमात् स्थूलशरीर उपाद्यभिमानित्वाच्च न तस्य अवस्थान्तरव्यापकत्वम्। एतावता किमुक्तं? मूर्तप्रपञ्चः एव विश्वेन अनुभूयते इति। तर्हि अमूर्तस्य अव्याकृतस्य ज्ञानमस्य भवति वा इति चेत् अनुमानेन तद् ज्ञातुं शक्नोति, परन्तु तस्य अपरोक्षतया अनुभवः विश्वस्य न भवति इति कृत्वा अयं व्यावहारिकमेव अनुभवति इति कृत्वा स्थूलशरीर उपाधि अभिमानित्वाच्च तैजसस्य प्राज्ञस्य च स्थूलशरीरे अभिमानः नास्ति, परन्तु विश्वस्य स्थूलशरीरे एव अभिमानः भवति। तदभिमानः तस्य वर्तते इति कृत्वा तस्य व्याप्तिः स्वप्नप्रपञ्चे वा सुषुप्तौ वा न भवति। अतः तस्य अवस्थान्तरव्यापकत्वं नास्ति। अवस्थान्तरव्यापकत्वं नाम अन्यस्यामवस्थायां वर्तमानजीववाची यः शब्दः तैजसः अथवा प्राज्ञः इति तद्वाच्यत्वं विश्वस्य नास्ति इत्यर्थः। शुक्तिरजतादिज्ञानानाम् अप्रामाणिकत्वात् तद्विषयस्य अव्यावहारिकत्वेपि इन्द्रियव्यापारकालीनत्वात् जागरणत्व उपपत्तिः। कश्चन प्रश्नः मध्ये उद्भावनीयः वर्तते, तदर्थम् इदम् उत्तरम् इत्याशयः। कः प्रश्नः? इदानीं जागरणकाले प्रामाणिकं गृहीतव्यं भवति। किमर्थं? प्रत्यक्षादिप्रमाणशतकेन व्यवह्रियमाणः प्रपञ्चः विश्वस्य विषयः इति। यद् अप्रमा भवति, अज्ञानरूपं भवति, किम् अन्यथा ज्ञानं भवति, यथार्थज्ञानमित्याशयः, तत्र विषयाः भवन्ति शुक्तिरूप्यादयः। ते अप्रामाणिकाः यद्यपि, परन्तु ते पदार्थाः यदा इन्द्रियव्यापारो भवति तस्मिन्नेव काले भवन्ति। अतः यत् पूर्वं लक्षणम् उक्तं वर्तते इन्द्रियवृत्तिकालीन अर्थोपलम्भः इति, तद् लक्षणम् अत्र अयथार्थज्ञानेषु अपि युज्यते। अतः तन्मनसि निधाय ये प्रातिभासिकपदार्थाः लोके जाग्रत्काले अनुभूयन्ते तेषां जागरणत्वम् इति लक्षणसहिततया उपपत्तिः सम्भवति। अग्रे गच्छामः। ज्ञानोत्पत्त्यादिप्रक्रिया च अधस्तादुक्ता एव। कथं ज्ञानमुत्पद्यते इति पूर्वं श्लोकेषु निरूपणं कृतमस्ति। एवं जाग्रद्भोगजनककर्मक्षये स्वप्नभोगजनककर्मोदये च सति निद्राख्यया तामस्या वृत्त्या स्थूलदेहाभिमाने दूरीकृते सर्वेन्द्रियेषु देवतानुग्रह अभावात् निर्व्यापारतया लीनेषु विश्वोऽपि लीनः इत्युच्यते। परन्तु पश्यन्तु, विश्वः नाम इदानीम् इन्द्रियवृत्तिकालीन अर्थोपलम्भे तादृश्याम् अवस्थायां तत्प्रपञ्चं यः अनुभवति, स्थूलप्रपञ्च अभिमानी यः सः विश्वः, सः स्वप्नकाले लीनो भवति। सः किमर्थं लीनो भवति इति चेत् तदानीम् इन्द्रियादीनां सर्वेषां लयः वक्तव्यः। लयः नाम कारणे सूक्ष्मरूपेण अवस्थानं। किमर्थम् इति चेत् तदानीं जाग्रद्भोगजनककर्माणां नाशो भवति, उपभोगेन तेषां नाशः भवति। तेषां कर्मणां नाशानन्तरं तत्फलं तदानीम् अनुभोक्तव्यं नावशिष्यते। ततश्च स्वाप्नभोगजनककर्मोदये, स्वप्नकाले किञ्चित् अनुभोक्तव्यमिति कर्म तत्पूर्वकं भवति। तेषां यदा उदयः भवति तदानीं निद्रा इति काचित् तामसी वृत्तिः उत्पद्यते। तया तामस्या वृत्त्या निद्रा इति संज्ञायुक्तया स्थूलदेहाभिमानः दूरीकृतो भवति। तावत्पर्यन्तं विश्वस्य अस्मिन् स्थूलशरीरे अहम् इत्यभिमानः भवति, परन्तु यदा तामसी वृत्तिरुत्पद्यते अस्मिन् शरीरे अहम् इत्यभिमानः न भवति।
अस्य अनुभवः प्रायशः सर्वेषाम् अस्ति एव। यदा अयमभिमानः दूरीकृतो भवति सर्वेषु इन्द्रियेषु देवतानुग्रहः नष्टो भवति। तत्तद् इन्द्रियस्य अभिमाने देवता का इत्युक्तं, यथा चक्षुषः अग्निः, एवं वागिन्द्रियस्य काचिदन्या देवता, अग्नि इन्द्र उपेन्द्रादयः, एवं प्रजापतिः यमः इत्यादयः अपि देवताः तत्र तत्र उक्ताः। तेषाम् अत्र अनुग्रहः तदानीं न्यूनः भवति इति कृत्वा इन्द्रियाणामपि तदानीं लयः वक्तव्यः। यदा इन्द्रियाणां लयो भवति तदानीं विश्वोऽपि लीनः इति उच्यते। तदानीमेव स्वप्नावस्था उदेति। तर्हि स्वप्नावस्थायाम् अर्थोपलम्भः एव भवति, इन्द्रियजन्यवृत्तयः तदानीं न भवन्ति इति आशयः। तर्हि कः नाम स्वप्नः इति वक्तव्यं, तदर्थं स्वरूपमुच्यते। तत्र च इत्युक्तौ स्वप्नावस्थायाम् अन्तःकरणगतवासनानिमित्तः इन्द्रियवृत्त्यभावकालीनः अर्थोपलम्भः। पूर्वं यद् लक्षणं कृतं तत्र कस्यचन अंशस्य वारणम् अत्र क्रियते। अर्थोपलम्भः इन्द्रियवृत्तिकालीनः आसीत् पूर्वं, परन्तु इदानीं स्वप्नावस्थायाम् इन्द्रियवृत्त्यभावकालीनः, यदा इन्द्रियवृत्तयः न भवन्ति अर्थोपलम्भश्च भवति, तदर्थोपलम्भकालः एव स्वप्नावस्था इत्युच्यते। इन्द्रियाणि न सन्ति, स्थूलपदार्थाः अपि न सन्ति चेत् कथम् अर्थोपलम्भः भवति इति प्रश्नः स्यात्। अतः तद् मनसि निधाय विशेषणत्वेनैव किञ्चित् पदं निवेशितम्। अन्तःकरणगतवासनानिमित्तः। अर्थोपलम्भे निमित्तं किम् इति चेत् अन्तःकरणगतवासनाः। जाग्रत्काले ये अनुभवाः उत्पन्नाः भवन्ति ते अनुभवाः अन्तःकरणे संस्कारं जनयन्ति। अन्तःकरणनिष्ठाः एते संस्काराः निमित्तानि सन्तः अर्थोपलम्भं प्रतिपादयन्ति, प्रयोजयन्ति इति व्यवस्था। अतः स्वप्नकाले इन्द्रियवृत्तयः न सन्ति चेदपि अर्थोपलम्भो भवति। इन्द्रियवृत्त्यभावकालीन अर्थोपलम्भः एव स्वप्नः इति योजना। तत्र मनः एव पश्यन्तु, अत्र इदानीम् अर्थरूपेण स्थूलपदार्थाः न सन्ति। तर्हि अत्र पदार्थः कः, पदार्थस्य उपादानकारणं किम् इति प्रश्नः स्यात्। तत्र मतभेदेन निरूपणं कृत्वा किं समीचीनं मतम् इति निरूपणम् अत्र आचार्यैः क्रियते। पश्यन्तु, तत्र मनः एव गजतुरगादि अर्थाकारेण विवर्तते, अविद्यावृत्त्या च ज्ञायते इति केचित्। केषाञ्चन अयम् आशयः वर्तते, मनः एव तदानीम् अन्तःकरणं भवति। इन्द्रियाणि न सन्ति चेदपि अन्तःकरणं तु भवति। अन्तःकरणं मनः एव गजतुरगादि अर्थाकारेण विवर्तते। गजः ज्ञायते, तुरगः नाम अश्वः। एते पदार्थाः इत्युक्तौ एतौ द्वावेव न, एतदुपलक्षिताः स्वप्ने अनुभूयमानाः सर्वेपि पदार्थाः ये सन्ति तदाकारेण मनः एव विवर्तते। विवर्तते नाम परिणमते इत्याशयः। तर्हि पदार्थरूपेण मनः परिणमते, तज्ज्ञानञ्च अविद्यावृत्तिः करोति। यतः अत्र पदार्थान् ग्रहीतुम् इन्द्रियवृत्तयः न सन्ति। तर्हि का वृत्तिः अत्र पदार्थं गृह्णाति इति चेत् अविद्यावृत्तिः पदार्थान् गृह्णाति इति केषाञ्चन अभिप्रायः। तथा च तेषां मते अयम् आशयः भवति, मनः पदार्थाकारेण परिणमते, पदार्थज्ञानाकारेण अविद्या परिणमते इति तेषाम् आशयः। परन्तु अन्यत् किञ्चित् मतं वर्तते। अविद्या एव शुक्तिरजतादिवत् स्वाप्नार्थ अध्यासाकारेण परिणमते, ज्ञायते च अविद्यावृत्त्या इत्यन्ये। वस्तुरूपेण परिणामोऽपि अविद्यया एव भवति, वस्तुज्ञानरूपेणापि अविद्यैव परिणमते इति अपरेषां सिद्धान्तः। किमर्थं? यथा लोके अस्माभिः अनिर्वचनीयरजतोत्पत्तिप्रक्रियायां शुक्तिरूप्यादिस्थाने उपादानं नास्ति इति कृत्वा अन्याः ख्यातयः वार्यन्ते, अन्यथा ख्यात्यादयः तथा वार्यन्ते। तर्हि तेन प्रश्नः पृच्छ्यते, तवापि मते अत्र रजतम् उत्पादयितुं किमपि उपादानं नास्ति खलु इति।
तत्र अस्माभिरुच्यते अविद्यावृत्तिः वर्तते, सा एव अविद्यावृत्तिः शुक्तिरजतादिरूपेण परिणमते, तज्ज्ञानाकारेण च स एव परिणमते। अविद्या एव रजतरूपेण रजतज्ञानाकारेण च परिणमते इति काचित् अस्माकं विशिष्टा प्रक्रिया। तत्र यथा अविद्यावृत्तिरेव प्रातिभासिकपदार्थाकारेण परिणमते, तद्वदत्रापि अविद्या एव स्वाप्निकः यः पदार्थः, स्वप्नकालीनः गजो वा भवतु, तुरगो वा भवतु, पिता पितामहादयः व्यक्तयः वा भवन्तु, तेन तेन रूपेण अविद्यावृत्तिरेव परिणमते। केवलं वस्तुरूपेण न, अपि तु तज्ज्ञानाकारेणापि अविद्यावृत्तिरेव परिणमते इति अन्यत् मतम्। तथा च अनयोः द्वयोः मतयोः किं मतं समीचीनम् इति प्रश्नः भवति। तदत्र पृष्ट्वा स्वयमेव उत्तरं वदन्ति। कः पक्षः श्रेयान्? उत्तरः नाम पश्चात् निरूपितः। पूर्वः पक्षः, उत्तरः पक्षः। द्वितीयं यद्मतं तदित्याशयः। अविद्यायाः एव सर्वत्र अर्थाध्यासज्ञान अध्यासयोः उपादानत्वेन क्लृप्तत्वात् इति एकं कम अपेक्षितं तत्र योजनार्थं। पश्यन्तु, द्वितीयः पक्षः श्रेयान् भवति। किमर्थम्? अविद्या एव प्रातिभासिकपदार्थानां कृते उपादानत्वेन क्लृप्ता वर्तते। जाग्रदवस्थायामेव ख्यातिस्थाने अध्यासस्थाने अर्थाध्यासोऽपि अज्ञानादेव भवति, अविद्यावृत्त्या भवति। ज्ञानाध्यासोऽपि अविद्यया एव भवति इति। अर्थाध्यासो नाम रजताकारेण परिणामः, ज्ञानाध्यासो नाम रजतज्ञानाकारेण परिणामः। एतदुभय अध्यासं प्रत्यपि अविद्या एव उपादानम् इति लोके सिद्धं। तर्हि लोके यत् क्लृप्तमस्ति तदेव अत्रापि स्वीकुर्मः चेत् लाघवं भवति। अतः सर्वत्र अर्थाध्यासज्ञानाध्यास उपादानत्वेन अविद्यायाः क्लृप्तत्वात्, क्लृप्तत्वं नाम सिद्धत्वात् अविद्या एव स्वाप्नपदार्थ उपादानभूता इति सिद्धान्तः, प्रतिज्ञा। परन्तु मनः तेन रूपेण परिणमते इत्यपि कुत्रचित् श्रूयते। तद्वाक्यं किमर्थं प्रयुज्यते? सः व्यवहारः किमर्थं भवति इति चेत्, अविद्या वस्तुरूपेण परिणमिता भवेत् चेत् तत्र निमित्तं किञ्चित् अपेक्षितं। तत्र निमित्तत्वेन मनोगतवासनाः तिष्ठन्ति। अतः निमित्तत्वेन भवन्ति इति कृत्वा केवलं मनःपरिणामः तत्र भवति इति केषाञ्चन वाक्यानि भवन्ति। वस्तुतः मनः तत्र उपादानं न इति आशयः। अग्रिमं वाक्यं पठामि। मनोगतवासनानिमित्तत्वेन च क्वचित् मनःपरिणामत्वं, स्वाप्निकस्य पदार्थस्य मनःपरिणामित्वं किमर्थमुच्यते इति चेत् तत्र मनोगतवासनाः निमित्तानि भवन्ति इति केवलम् आशयेन तत्र सः व्यवहारः, न तु मनः एव परिणामी इत्याशयः। इति एवम् एतावदुत्तरं जातम्। अत्र कश्चन प्रश्नो भवति, ननु अत्र किञ्चित् पूर्वं वक्तव्यम्। आत्मनः स्वयं प्रकाशत्वं वयं जानीमः, श्रुतिषु प्रतिपादितः अयं विचारः। परन्तु आत्मनः स्वयं ज्योतिष्त्वं, स्वयं प्रकाशत्वं यत् सर्वदापि भवति, परन्तु स्वप्न अवस्थायामेव अभिव्यज्यते। श्रुतिः एवं वदति, अत्रायं पुरुषः स्वयं ज्योतिर्भवति इति। अत्र नाम स्वप्नावस्थायां यदि आत्मनः स्वयं प्रकाशत्वम् इति स्वरूपं तत् सर्वदापि भवति, केवलं स्वप्ने एव भवति इति किमर्थमुच्यते इति चेत्, आत्मनः प्रकाशकत्वेन अन्यत् किमपि नास्ति। जाग्रदवस्थायां सूर्यप्रकाशादयः आलोकाः सन्ति, वस्तुज्ञानार्थम् इन्द्रियवृत्तयः सन्ति इति कृत्वा तत्र चैतन्यस्य अभिव्यक्तिः भवितुं, चैतन्यस्य अभिव्यक्तिं सम्पादयितुं आत्मातिरिक्तानां पदार्थानां निरूपणं कर्तव्यं भवति। सुषुप्तौ तु तत्र अभिव्यक्तिः अनुभूयते इत्येव नास्ति। परन्तु स्वप्नकाले आत्मनः प्रकाशनं, चैतन्यस्य अभिव्यञ्जनम् अन्येन केनापि न क्रियते इति कृत्वा अत्र स्वप्नकाले आत्मा स्वयं ज्योतिः इति निर्णयं करोति श्रुतिः। यदि मनः अपि तत्र वर्तते,
तर्हि मनः आत्मनः प्रकाशनं करोति। मनः निमित्तं चेत् आत्मप्रकाशने तत्रापि आत्मनः स्वयं ज्योतिष्त्वं भग्नं भवति खलु इति प्रश्नः भवति। पश्यन्तु, ननु तदा मनसः दृश्याकारपरिणाम अनभ्युपगमे द्रष्टृत्वसम्भवेन आत्मनः स्वयं ज्योतिष्व असिद्धिः इति चेत् तदा मनः एव दृश्याकारेण न परिणमते। मनः तेन रूपेण न परिणमते चेत् मनोवच्छिन्नं चैतन्यं प्रमाता भवति। मनोवच्छिन्नं चैतन्यं प्रमाता चेत् आत्मनः प्रमातृत्वं तदानीम् आगच्छति। प्रमातृत्वम् आगतं चेत् स्वयं ज्योतिष्त्वं तत्रापि निरूपयितुं न शक्यते इति कृत्वा तस्य द्रष्टृत्वं सम्भवति इत्यतः स्वयं ज्योतिष्त्वं निरूपयितुं न शक्यते। तदानीं श्रुतिविरोधः इत्याशयः। एवं प्रश्नश्चेत् उत्तरमुच्यते स्वयं ज्योतिष्त्व असिद्धिः इति चेत् न। बहिरिन्द्रियजन्यवृत्त्यभावेन किञ्चित् निमेषपञ्चकं स्वीकरोमि। बहिरिन्द्रियजन्यवृत्त्यभावेन तदानीं मनसः अग्राहकत्वात् तत्सहकारेणैव तस्य ग्राहकत्वनियमात् सवृत्तिक अन्तःकरणावच्छिन्नस्यैव चैतन्यस्य प्रमातृत्वनियमात् तदा अन्तःकरणसत्त्वेपि प्रमात्रभावः। पश्यन्तु, अन्तःकरणावच्छिन्नं चैतन्यं प्रमात्रचैतन्यं, परन्तु तदन्तःकरणं कीदृशं भवेत् इति चेत् जागृत्कालेन इन्द्रियवृत्तिसहितं भवेत्। जागृतावस्थायाम् इन्द्रियाणि सन्ति, इन्द्रियवृत्तयश्च भवन्ति। ताभिः वृत्तिभिः सहितं यदन्तःकरणं तादृश अन्तःकरणावच्छिन्नं चैतन्यमेव प्रमाता। स्वप्नकाले तु इन्द्रियवृत्तयः न सन्ति, तर्हि केवलं मनः अस्ति चेत् मनोवच्छिन्नं चैतन्यं प्रमाता इति वक्तुं न शक्यते। यदा एव तस्य प्रमातृत्वं तदानीमेव सः कर्ता, तदानीमेव सः द्रष्टा इति वक्तुं शक्यते। तर्हि अत्र तु मनः केवलमस्ति, अन्तःकरणवृत्तयः न सन्ति, इन्द्रियजन्यवृत्तयः न सन्ति। इन्द्रियजन्यवृत्तयः इत्युक्तौ प्रत्यक्षादिप्रमाणजन्यवृत्तयः ताः अत्र मनसा सह न सन्ति इति कृत्वा ताभिः रहितं मनः यदि अवच्छेदकं तदानीं चैतन्यस्य प्रमातृत्वं प्रमाणव्यापारजनकत्वं द्रष्टृत्वं न सिद्ध्यति। तदानीं तस्य स्वयं ज्योतिष्त्वं वक्तुं शक्यते इति आशयः। पंक्तिं योजयामि। बहिरिन्द्रियजन्यवृत्त्यभावेन बाह्यानि इन्द्रियाणि तद्वारीकृत्य याः वृत्तयः जायन्ते ताः स्वप्नकाले न सन्ति इति कृत्वा तदानीं मनसः अग्राहकत्वं, मनः इन्द्रियवृत्तिं द्वारीकृत्य कमपि पदार्थं न गृह्णाति। तत्सहकारेणैव तस्य ग्राहकत्वनियमात् मनः अर्थग्राहकं कदा इन्द्रियवृत्त्या सहितं चेदेव। स्वप्नकाले तु इन्द्रियवृत्तयः एव न सन्ति, अतः तद्राहित्यात् मनः न ग्राहकम्। सवृत्तिक अन्तःकरणावच्छिन्नस्यैव चैतन्यस्य प्रमातृत्वनियमाच्च। जीवचैतन्यं कदा प्रमातृचैतन्यं भवति? अन्तःकरणवृत्तिसहितं सद्मनः यदि अवच्छेदकं तर्हि एव। अतः सवृत्तिकं वृत्तिसहितं यदन्तःकरणं तदवच्छिन्नं चैतन्यमेव प्रमातृ इति नियमः। अतः अत्र अन्तःकरणवृत्तयः इन्द्रियजन्य अन्तःकरणवृत्तयः न सन्ति इति कृत्वा अन्तःकरणम् इन्द्रियवृत्तिरहितं तदवच्छिन्नं चैतन्यं न द्रष्टृ। अतः अत्र स्वयं ज्योतिष्त्वं वक्तुं शक्यते इति समाधानं दत्तम्। अस्तु, एतावत्पर्यन्तं जाग्रदवस्थायाः स्वप्नावस्थायाश्च निरूपणं कृतम्। इतः परं स्वयं ज्योतिष्त्वनिरूपणं समाप्य एतदुत्तरम् अस्य स्वाप्नप्रपञ्चस्य कः अधिष्ठाता भवति, अस्य परिणामः कथम् उपपादनीयः इति विचारः पश्चात् अनुवर्तते। एतावत्पर्यन्तं निर्दिष्टस्य भागस्य व्याख्यानं सम्पन्नमस्ति। ह्यः अन्ते प्रश्नौ आस्तां पादस्य नाभसत्वं कथमिति। तत्र क्रमः एव विचिन्त्य योजनीयः भवति। वाक् आकाशात् जायते चेत् तदानीं पादस्य तैजसत्वं निरूपितं। तेजोमयी वाक् इति श्रुतिं मनसि निधाय
तदेव प्रमाणत्वेन योजयित्वा यदि वागिन्द्रियं तेजसः सकाशात् उत्पद्यते अन्येषां च इन्द्रियाणाम् अन्यदन्यत् भूतजन्यत्वं दृष्टमस्ति इति कृत्वा किम् अनुमानेन इदम् अवशिष्टम् इन्द्रियं नभसः जन्यम् इति अनुमानप्रमाणेन पादस्य नाभसत्वं पारिशेष्यानुमानेन पादस्य नाभसत्वं योजयितुं शक्यते इति तत्प्रश्नस्य उत्तरं। तमः अस्ति इत्यत्र प्रमाणं पृष्टं, तत्र नीलं तमश्चलति इति अनुभवादिकमेव प्रमाणं भवति। इदं ह्यः पूर्वमपि उक्तं, पुनः स्मारयितवान्। अन्ये केऽपि प्रश्नाः सन्ति चेत् तत्र प्रष्टुं शक्यन्ते। प्रवीणाचार्यः। आचार्य भवतु वा प्रश्नाः? समयः जातः वर्तते। एवम्, अस्तु, अत्र समापनं करोमि। प्रश्नान् भवन्तः ग्रूप् मध्ये प्रष्टुं शक्नुवन्ति, उत्तराणि तत्रैव दीयन्ते। यः प्रदर्शितं तत् PDF अहं ग्रूप् मध्ये शेर् करिष्यामि। अत्र मङ्गलं करोमि। श्रीशङ्कराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्रश्रवणालसानां बोधाय कुरुवे कमपि प्रयत्नम्। एतावत्पर्यन्तम् अस्माकं वेदविज्ञानगुरुकुले पठित्वा तिरुपति विश्वविद्यालये विद्यावारिधिं प्राप्नुवन्तः सन्ति ये भोजराजाचार्याः, ते दिनत्रयं यावत् सम्यकेव सरलतया अत्यन्तं सरसतया च एताः कक्षाः स्वीकृतवन्तः सन्ति। एते तत्र लघु लघु विषयान् अपि सम्यकेव PPT इत्यादि दर्शयित्वा सम्यकेव अस्मान् अवधारितवन्तः सन्ति। एतेभ्यः वेदविज्ञानशोधसंस्थानपक्षतः वेदविज्ञानगुरुकुलपक्षतश्च हार्दाः धन्यवादाः वितीर्यन्ते। एवम् अग्रिमा कक्षा अग्रिममङ्गलवासरे भविष्यति। एवं सश्रद्धं वयम् अत्र भागं गृह्णीमः इति प्रार्थयित्वा विरम्यते। अवकाशप्रदातृभ्यः सर्वेभ्यः धन्यवादाः। विरमामि।